श्रीव्यासकृत पितृस्तोत्रम् जाबालिरुवाच गुरून्वद्महाभाग वेदव्यास जगद्गुरु गुरुणां तारतम्यञ्च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुः ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृतः पत्न्यः पितामहादीनां तथैव गुरुवः स्मृतः एतुषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः पितृर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदते यत्नातु पितरं यस्तु क्रियत्पुण्यं च कारयेत् स तप्तपुण्यफलं कोटि गुणमाप्नोत्यसंशयः। शृण्वक्षेः पितुस्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवं येन तुष्टाव पितरं सतं। गुरून्वद्महाभाग वेदव्यास जगद्गुरु गुरुणां तारतम्यञ्च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुः ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृतः पत्न्यः पितामहादीनां तथैव गुरुवः स्मृतः एतुषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः पितृर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदते यत्नातु पितरं यस्तु क्रियत्पुण्यं च कारयेत् स तप्तपुण्यफलं कोटि गुणमाप्नोत्यसंशयः। शृण्वक्षेः पितुस्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवं येन तुष्टाव पितरं सतं। गुरून्वद्महाभाग वेदव्यास जगद्गुरु गुरुणां तारतम्यञ्च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुः ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृतः पत्न्यः पितामहादीनां तथैव गुरुवः स्मृतः एतुषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः पितृर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदते यत्नातु पितरं यस्तु क्रियत्पुण्यं च कारयेत् स तप्तपुण्यफलं कोटि गुणमाप्नोत्यसंशयः। शृण्वक्षेः पितुस्तोत्रं विष्णवे ब्रह्मणोदितं
नाभिपद्मोद्भवं येन तुष्टावपितरं सतम्। गुरुन्वद्महाभाग वेदव्यास जगद्गुरु गुरुणां तारतम्यञ्च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पितुः ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृतः। पत्न्यः पितामहादीनां तथैव गुरुवः स्मृतः। एतुषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदते। यत्नातु पितरं यस्तु क्रियत्पुण्यं च कारयेत् स तप्तपुण्यफलं कोटिगुणमाप्नोत्यसंशयः। शृण्वक्षेः पितुस्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवं येन तुष्टावपितरं सतम्। गुरुन्वद्महाभाग वेदव्यास जगद्गुरु गुरुणां तारतम्यञ्च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पितुः ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृतः। पत्न्यः पितामहादीनां तथैव गुरुवः स्मृतः। एतुषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदते। यत्नातु पितरं यस्तु क्रियत्पुण्यं च कारयेत् स तप्तपुण्यफलं कोटिगुणमाप्नोत्यसंशयः। शृण्वक्षेः पितुस्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवं येन तुष्टावपितरं सतम्। गुरुन्वद्महाभाग वेदव्यास जगद्गुरु गुरुणां तारतम्यञ्च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पितुः ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृतः। पत्न्यः पितामहादीनां तथैव गुरुवः स्मृतः। एतुषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदते। यत्नातु पितरं यस्तु क्रियत्पुण्यं च कारयेत् स तप्तपुण्यफलं कोटिगुणमाप्नोत्यसंशयः। शृण्वक्षेः पितुस्तोत्रं विष्णवे ब्रह्मणोदितं
नाभिपद्मोद्भवं येन तुष्टावपितरं सतम्। गुरुन् वद्महाभाग वेदव्यास जगद्गुरु गुरुणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पितुः ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृतः। पत्न्यः पितामहादीनां तथैव गुरुवः स्मृतः। एतुषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदते। यत्नातु पितरं यस्तु क्रियत्पुण्यं च कारयेत् स तप्तपुण्यफलं कोटिगुणमाप्नोत्यसंशयः। शृण्वक्षेः पितुस्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवं येन तुष्टावपितरं सतम्। गुरुन् वद्महाभाग वेदव्यास जगद्गुरु गुरुणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पितुः ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृतः। पत्न्यः पितामहादीनां तथैव गुरुवः स्मृतः। एतुषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदते। यत्नातु पितरं यस्तु क्रियत्पुण्यं च कारयेत् स तप्तपुण्यफलं कोटिगुणमाप्नोत्यसंशयः। शृण्वक्षेः पितुस्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवं येन तुष्टावपितरं सतम्। गुरुन् वद्महाभाग वेदव्यास जगद्गुरु गुरुणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पितुः ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृतः। पत्न्यः पितामहादीनां तथैव गुरुवः स्मृतः। एतुषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदते। यत्नातु पितरं यस्तु क्रियत्पुण्यं च कारयेत् स तप्तपुण्यफलं कोटिगुणमाप्नोत्यसंशयः। शृण्वक्षेः पितुस्तोत्रं विष्णवे ब्रह्मणोदितं
नाभिपद्मोद्भवं येन तुष्टावपितरं सतम्। गुरुन् वद्महाभाग वेदव्यास जगद्गुरु गुरुणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पितुः ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृतः। पत्न्यः पितामहादीनां तथैव गुरुवः स्मृतः। एतुषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदते। यत्नातु पितरं यस्तु क्रियत्पुण्यं च कारयेत् स तप्तपुण्यफलं कोटिगुणमाप्नोत्यसंशयः। शृण्वक्षेः पितुस्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवं येन तुष्टावपितरं सतम्। गुरुन् वद्महाभाग वेदव्यास जगद्गुरु गुरुणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पितुः ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृतः। पत्न्यः पितामहादीनां तथैव गुरुवः स्मृतः। एतुषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदते। यत्नातु पितरं यस्तु क्रियत्पुण्यं च कारयेत् स तप्तपुण्यफलं कोटिगुणमाप्नोत्यसंशयः। शृण्वक्षेः पितुस्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवं येन तुष्टावपितरं सतम्।